इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। आदौ मुख्यवार्ताः। नागरिक उड्डयन मन्त्रालयेन इण्डिगो विमानस्य यात्रिभ्यः लम्बितदेयराशिः विलम्बेन विना सद्यः प्रदानार्थं निर्देशः प्रसारितः। अपि च प्रोक्तं यत् सर्वासु निरस्तबाधितवैमानिकसेवासु लम्बितदेयराशिः प्रक्रिया श्वः रात्रौ 8 यावत् प्रपूरयिष्यति। वित्तमन्त्री निर्मला सीतारमणवर्या उक्तवती यत् करव्यवस्थां सरलीकर्तुं केन्द्रप्रशासनं कार्यं कुर्वन् अस्ति, तथा च आयकरः सम्प्रति पुनः कठिनप्रक्रिया न भविष्यति इति। अद्य राष्ट्रं भारतरत्न बाबासाहेब भीमराव अम्बेडकरस्य 70तमस्य महापरिनिर्वाणदिवसमाधृत्य श्रद्धाञ्जलिं समर्पयति। अपि च विशाखापट्टनमे तृतीयाम् अन्तिमायां च एकदिवसीय क्रिकेट् क्रीडायां प्रथम क्रीडयता दक्षिणाफ्रिकादलेन भारतदलाय 170-200 धावनाङ्कानां लक्ष्यं समुपस्थापितम्। अथ वार्ताः विस्तरेण। नागरिक उड्डयन मन्त्रालयेन इण्डिगो विमानस्य यात्रिभ्यः लम्बितदेयराशिः विलम्बेन विना सद्यः प्रदानार्थं निर्देशः प्रसारितः। मन्त्रालयेन प्रोक्तं यत् सर्वासु निरस्तबाधितवैमानिकसेवासु लम्बितदेयराशिः प्रक्रिया श्वः रात्रौ 8 यावत् प्रपूरयिष्यति। वैमानिकसेवाः निर्दिष्टाः यत् तेभ्यः यात्रिभ्यः पुनर्निर्धारणशुल्कं न गृहीतं येभ्यः यात्रासेवा विमाननिरस्तीकरणात् प्रभाविता। एतादृशी स्थितिः तावत् पर्यन्तं प्रभावी भविष्यति यावत् पर्यन्तं स्थितिः सामान्या न भविष्यति। अस्य उद्देश्यं विपणिषु मूल्यनिर्धारणम् अनुशासनसन्धारणम् एव वर्तते। सममेव वरिष्ठनागरिकाणां, छात्राणां, रुग्णानां च उत्पीडनम् अपाकरणं वर्तते। वित्तमन्त्री निर्मला सीतारमणवर्या उक्तवती यत् करव्यवस्थां सरलीकर्तुं केन्द्रप्रशासनं कार्यं कुर्वन् अस्ति, तथा च आयकरः सम्प्रति पुनः कठिनप्रक्रिया न भविष्यति इति। अद्य नवदिल्ल्यां स्वायत्तपत्रकारिता संस्थायाः शिखरसम्मेलनं सम्बोधितवती सा अवदत् यत् नागरिकाणाम् उत्थानाय आयकरस्य करप्रणालीं पारदर्शितां सरलां च कर्तुम् आवश्यकता अस्ति। सा अवदत् यत् विगतवर्षद्वये प्रशासनं निरन्तरं सीमाशुल्कं न्यूनीकरोति, तथा च सीमाशुल्कं सरलम्, अधिकं पारदर्शिं च कर्तुं प्रयासरतो वर्तते। अद्य राष्ट्रं भारतरत्न बाबासाहेब भीमराव अम्बेडकरस्य 70तमस्य महापरिनिर्वाणदिवसमाधृत्य श्रद्धाञ्जलिं समर्पयति। अस्मिन् अवसरे राष्ट्रनिर्माणे बाबासाहेबस्य अद्वितीयं योगदानं प्रकाशयितुं देशे बहवः कार्यक्रमाः आयोजिताः। राष्ट्रपतिः द्रौपदी मुर्मुः, उपराष्ट्रपतिः CP राधाकृष्णन्, प्रधानमन्त्री नरेन्द्र मोदी, लोकसभा अध्यक्षः ओम बिर्ला सहैव अन्यगणमान्यजनैः अद्य नवदिल्लीस्थ संसदपरिसरे भारतीयसंविधाननिर्मातुः डॉक्टर भीमराव अम्बेडकरस्य महापरिनिर्वाणदिवसावसरे पुष्पाञ्जलिं समर्पितवन्तः। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। भारत-रूस-देशयोः 30-200 यावत् द्विपक्षीयव्यापारं $100 मितं कर्तुं सङ्कल्पं विहितवन्तौ। नवदिल्ल्यां रूसदेशस्य राष्ट्रपतिना व्लादिमीर पुतिनेन सह भारत-रूस-वैश्विकमञ्चं सम्बोधयता प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् द्वयोः नेतृयोः मध्ये चर्चाः सङ्केतितं यत् द्विपक्षीयव्यापारलक्ष्याः निर्धारितकालात् पूर्वमेव पूर्णाः भविष्यन्ति। स अवदत् यत् व्यापाराय सरलाः, विश्वसनीयाः च प्रणाल्यः निर्माणं क्रियन्ते। स अवदत् यत् भारतस्य यूरेशिया आर्थिकसङ्घयोः मध्ये मुक्तव्यापारसन्धेः चर्चाः आरब्धाः। पुतिन और मैंने 2030 तक द्विपक्षीय व्यापार को $100 बिलियन का लक्ष्य को पार करने का हमने निर्धार किया था। हम उस लक्ष्य को समय से पहले पूरा करने के संकल्प के साथ आगे बढ़ रहे हैं। टैरिफ और नॉन टैरिफ बैरियर्स को कम किया जा रहा है। पिछले 11 वर्षों में भारत में जिस स्पीड और स्केल के साथ हमने बदलाव किए हैं वह अभूतपूर्व है। रिफॉर्म, परफॉर्म एंड ट्रांसफॉर्म, इस सिद्धांत पर चलते हुए भारत तेजी से विश्व की तीसरी सबसे बड़ी इकोनॉमी बनने की ओर आगे बढ़ रहा है। प्रधानमन्त्रिणा उक्तं यत् कस्यापि व्यापारः वा कूटनीतिः वा भवेत्, उभयोः देशयोः मध्ये पारस्परिकविश्वासः अस्ति।
सः अवदत् यत् भारत-रूस सम्बन्धानां बृहत्तमं सामर्थ्यम् अस्मिन् विश्वासे एव अस्ति। अयं विश्वासः संयुक्तप्रयत्नान् दिशां गतिं च प्रददाति। भारत आज दुनिया की स्किल कैपिटल के रूप में उभर रहा है। रूस की डेमोग्राफिक और इकोनॉमिक प्रायोरिटीज को देखते हुए यह साझेदारी दोनों देशों के लिए अत्यंत उपयोगी है। जब हम भारत के टैलेंट को रूसी भाषा और सॉफ्ट स्किल में ट्रेनिंग देंगे तो हम मिलकर एक ऐसी रशिया रेडी वर्कफोर्स तैयार कर सकते हैं जो दोनों देशों की शेयर्ड प्रॉस्पेरिटी को गति देगी। प्रधानमन्त्रिणा उल्लेखितं यत् भारतं रूसदेशः च निर्धारितकालात् पूर्वमेव एतत् लक्ष्यं प्राप्तुं दृढनिश्चयेन अग्रे गच्छतः। श्रीमोदिना उक्तं यत् उभयोः देशयोः नागरिकाणां कृते अतिरिक्तशुल्कस्य अन्यशुल्कस्य च बन्धनं न्यूनं कुर्वन्ति। सः अवदत् यत् एतेषां प्रयत्नानां वास्तविकशक्तिः उद्योगजगति अस्ति। प्रधानमन्त्रिणा सबलं प्रतिपादितं यत् उद्योगप्रतिनिधीनाम् ऊर्जा, नवीनता, महत्वाकांक्षा च भारत-रूसदेशयोः पारस्परिकसम्बन्धान् सुदृढाः कुर्वन्ति। श्रीमोदी उक्तवान् यत् भारतं रूसदेशः च अधुना नवीनतायाः सहनिर्माणस्य च नूतनयात्रायाः आरम्भं कृतवन्तौ। सः अवदत् यत् भारतं वैश्विकसमाधानस्य स्थायि समाधानं विकसितुं रूसदेशेन सह कार्यं कर्तुं तत्परः वर्तते। प्रधानमन्त्रिणा उक्तं यत् भारतं विश्वस्य कौशलराज्यरूपेण उद्भवति तथा च भारतस्य युवसु वैश्विक आवश्यकतानां पूर्तेः क्षमता अस्ति। श्रीमोदिना उक्तं यत् शिखरसम्मेलने भारत-रूसदेशः च द्वयोः देशयोः नागरिकाणां कृते पर्यटकानां विषये अनेकाः महत्त्वपूर्णाः निर्णयाः कृताः, येन द्वयोः देशयोः पर्यटनं संवर्धयिष्यति, अपि च नूतनाः वृत्त्यवसराणां सृजनं भविष्यति। भारत अफोर्डेबल, एफिशिएंट ईवीज, टू व्हीलर्स और सीएनजी मोबिलिटी सॉल्यूशंस में आज ग्लोबल लीडर है। रूस एडवांस मटेरियल का बड़ा प्रोड्यूसर है। हम मिलकर ईवी मैन्युफैक्चरिंग, ऑटोमोटिव कंपोनेंट्स और शेयर्ड मोबिलिटी टेक इसमें साझेदारी कर सकते हैं। इससे हम न केवल अपनी जरूरतों को पूरा कर सकेंगे बल्कि ग्लोबल साउथ, विशेषकर अफ्रीका के विकास में भी योगदान दे सकते हैं। प्रधानमन्त्री नरेन्द्रमोदिनः विशिष्टः पारस्परिकसम्भाषणाधारितकार्यक्रमः परीक्षा पे चर्चा इत्यस्य नवम संस्करणात् प्राक् माइगोव पोर्टल इत्यत्र एका राष्ट्रव्यापी प्रतियोगिता प्रचलति। एषा साक्षात् प्रणालिका आधारित बहुविकल्पीय प्रश्नाधारित प्रतियोगिता वर्तते। एषा प्रतियोगिता आगामि वर्षे जनवरी 11 दिनाङ्कं यावत् प्रचलिष्यति। कक्षा 6तः 12 पर्यन्तं सर्वे छात्राः, शिक्षकाः, अभिभावकाश्च अस्यां प्रतियोगितां भागं ग्रहीतुं शक्यन्ते। एतस्यां गतिविध्यां सफलेभ्यः पञ्जीकृतप्रतिभागिभ्यः माइगोव पोर्टल पक्षतः सहभागिता प्रमाणपत्रं प्रदास्यते। परीक्षा पे चर्चा आगामि वर्षे जनवरी मासे आयोजयिष्यति। अत्र देशस्य विदेशस्य च छात्राः, अभिभावकाः, शिक्षकाश्च प्रधानमन्त्रिणा साकं वार्तालापं करिष्यन्ति। गृहसहकारिता मन्त्री अमित शाह प्रोक्तवान् यत् प्रशासनेन दुग्धोत्पादकक्षेत्रे एकम् इकोनॉमी मॉडल सर्कुलर प्रभावीकृत्य आगामिषु 5 वर्षेषु पशुपालकानां वृत्तिषु 20% वृद्धेः लक्ष्यं निर्धारितम्। श्रीशाह गुजरातस्य सनादर क्षेत्रे बनास डेयरी इत्यस्य बायो सीएनजी एवं उर्वरक संयन्त्रस्य उद्घाटनं कृतवान्। असौ बनास डेयरी इत्यस्य अत्याधुनिक 150 TPS दुग्धचूर्ण शिशु आहार संयन्त्रस्य भूमिपूजन अनन्तरम् एकां जनसभां सम्बोधितवान्। गृहमन्त्री अद्य बनास डेयरी इत्यत्र सहकारिता मन्त्रालयस्य संसदीय परामर्शदात्री समित्या तृतीय उपवेशनस्य अध्यक्षताम् अपि करिष्यति। सर्वोच्च न्यायालयेन आश्वासनं प्रदत्तं यत् न्यायिकप्रक्रियायाम् आर्टिफिशियल् इण्टेलिजेन्स् AI इत्यस्य प्रयोगस्य प्रकरणे न्यायाधीशाः अधिकसतर्कतां परिपालयन्ति। न्यायालयेन प्रतिपादितं यत् एतादृशाः प्रविध्याः न्यायिकप्रक्रियायां बाधकाः न भविष्यन्ति। मुख्यन्यायाधीशस्य सूर्यकान्तस्य, न्यायमूर्तिः जयमाल्याः वागचीवर्यस्य अध्यक्षतायुतायाः न्यायिकप्रणाल्यां विषयों विचाराधीनः आसीत्। विज्ञानप्रविधिमन्त्रालयेन द्वारा समायोजितः 11तमः भारत अन्ताराष्ट्रीय विज्ञान महोत्सवः IISF इत्यस्य प्रथमसत्रम् अद्य पञ्चकुलायाः दशहरा प्राङ्गणे प्रारब्धम्। विज्ञानप्रविधिमन्त्रिणा डॉ जितेन्द्र सिंहेन हरियाणायाः सामाजिक न्याय सशक्तीकरण मन्त्रिणा श्रीकृष्णा बेदी च भारतीय अन्ताराष्ट्रीय विज्ञान महोत्सवः IISF इति उद्घाटितः। विशाखापत्तनमे तृतीयाम् अन्तिमायां च एकदिवसीय क्रिकेट क्रीडायां प्रथमं क्रीडयता दक्षिणाफ्रिकादलेन भारतदलाय 170 200 धावनाङ्कानां लक्ष्यं समुपस्थापितम् इति वार्ताः।